सर्वेभ्यो नमो नमः। न जाने विद्यते किं तन्माधुर्यमत्रो संस्कृते सर्वदैव समुन्मत्ता येनो वैदेशिका वयम् यावद् भारतवर्षं स्याद् यावद् विन्ध्य हिमाचलौ यावद् गंगा च गोदा च तावदेव हि संस्कृतम् अमृतं मधुरं सम्यक् संस्कृतं हि ततोधिकं देवभोग्यमिदं यस्मात् देवो भासेति कथ्यते। आंग्लपंडितस्य होरस विल्सन महाभागस्य सा अतुला उक्तिरियं या अद्यापि तात्पर्यम् आवहति तात्पर्यम् आपनोति। आदौ विश्व संस्कृत दिवस दिवसावसरे सर्वेषां स्वागतम् अभिनन्दनानि च सर्वेभ्यो नमस्काराः शुभाशयाश्च। वैज्ञानिक प्रवराः मन्याः डॉक्टर ओम प्रकाश पांडे महाभागाः प्राध्यापिकाः डॉक्टर रत्ना मित्रो महाभागाः प्राध्यापिकाः मन्याः डॉक्टर सुखदा गांगुली महाभागाः देवव्रत बेरा महाभागाः मयूख मुखर्जी महाभागा पार्थप्रतिम चक्रवर्ती महोदयाः उपाचार्य पदम अलंकुरवत्यः तत्र भवत्यः प्राध्यापिकाः मन्याः डॉक्टर सोमा बंदोपाध्याय महोदयाः संसद जीवित पुरुषाः मन्याः डॉक्टर सुरेश कुमार बनर्जी महाभागाः एतान् सर्वान् बुधान् नमस्करोमि भूभुवः सर्वान् एव विदुषः वर्धापनं च विज्ञापयामि। अद्य श्रावणपूर्णिमा अस्यां तिथौ भारतवर्षे प्राचीनकालाद् एव सदाचारप्रथारूपेण वेदपाठः आरभ्यते। अद्यतने दिने रक्षाबंधनम् अपि आयोज्यते। अतएव संस्कृतस्य रक्षा कर्तव्या इति मन्येहम्। एकोनसप्तत्यधिकम् एकोनविंशतिशतम् इति संवत्सरात् प्रभृति प्रत्येकस्मिन् वर्षे श्रावणपूर्णिमायां विश्व संस्कृत दिवस सादरं उद्याप्यते सर्वत्र एव। अत्र विश्व संस्कृत दिवस इति कथमुच्यते? विश्व शब्दस्य तात्पर्यम् अत्र किम् इति बहुविधैः आंतर्जातिक संगठनैः अपि अद्यतने दिने संस्कृत दिवसस्य पालनं भवति भूते इति इत्यर्थ। बहुविधैः प्रातिष्ठानिकैश्च अपि अद्य दिनं संस्कृत दिवसे दिवसरूपेण उद्यापितव्यम् इति अभिमतम्। परं भारतवर्षे संस्कृतस्य गुरुत्वं किम् आवहति इति अद्य न तु प्रश्नः, परं एषः तु अवश्यमेव एकः प्रश्नः जायते। आधुनिकभारते संस्कृतस्य अवस्थानं कीदृशं जातमिति, अर्थात् वस्तुतस्तु भारतवर्षे संस्कृतस्य गुरुत्वं निश्चितमेव, परं एषः प्रश्नः अवश्यमेव जायते वर्तमानभारते संस्कृतस्य अवस्थानं किं गुरुत्वमावहति इति। वस्तुतस्तु बहुलो सामाजिको राजनैतिक कारणाभ्यां मध्ययुगस्य अन्तिमभागात् एव संस्कृतभाषायाः विपर्जानः विपर्यासः समजनि। मध्ययुगात् एव संस्कृतस्य विपर्यासः समजनि। स्वतन्त्रतान्दोलनकाले
स्वाधीनता प्राप्ते अनन्तरं च संस्कृतस्य परिस्थिति कियद् रूपेण भिन्ना जाता इति वक्तुं शक्यते। परन्तु कतिपय वर्षात् प्रागेव संस्कृतभाषायाः प्रयोगविषये जनानां भारतवासिनां मनस्सु विविधाः प्रश्नाः सञ्जाता आसन्। केवलं दैवकर्जादिषु संस्कृतस्य उपयोगो वर्तते इति केषाञ्चित् मतम् आसीत्। केवलं दैवकर्जादिषु संस्कृतस्य उपयोगः इति भारतवासीभिः मन्यते, तत्तु संस्कृतविषये। परम् अधुना अवश्यमेव पुनरपि भिन्नचित्रं कुत्रापि परिलक्ष्यते। एतत्तु अवश्यमेव आनन्दकारणं हर्षजनकं यत् विश्वसंस्कृतदिवसः बहुविधैः संस्कृतरसिकैः प्रातिष्ठानिकैश्च सादरम् उद्याप्यते। परं एतदपि अवश्यमेव चिन्तनीयं यत् किमेतत् गौरवजनकं, किमेतत् आह्लादजनकं, किमेतत् सत्यं हर्षजनकं, किमेतत् एकदृष्ट्या न व्रीराजनकं चापि लज्जाजनकं चापि संस्कृतदिवसोद्यापनं संस्कृतसप्ताहपालनमिति। एतदपि चिन्तनीयं प्रतिदिनं स्यात् संस्कृतदिनं, कथम् एकदिनमिति। प्रतिदिनं स्यात् संस्कृतदिनं, निर्धारितो संस्कृतदिवसयापनेन किमत्र प्रयोजनमस्ति, किं प्रयोजनं, किमर्थं तु संस्कृतसप्ताहपालनमिति, कथं संस्कृतसप्ताहपालनीयः सर्वैः इति मन्यते। एतत् किं न अगौरवात्मकं, यत् अद्यापि एषः प्रश्नो जनमनसि प्रायेण एव जायते, किमस्ति विशिष्टं संस्कृते, किमस्ति किमस्ति विशिष्टं संस्कृतसाहित्ये, किमस्ति विशिष्टं संस्कृतभाषायां, का हानिः संस्कृतस्य अपठने अपाठने वा, का एव आवश्यकता संस्कृतस्य रक्षाबन्धने। एतत्तु आश्चर्यजनकमेव, अद्यापि भारतवर्षे संस्कृतस्य गुरुत्वविषये प्रयोजनविषये प्रश्नो जायते। परं भारतवर्षस्य इतिहासो पुनरुद्धारे सार्वभौमिकसंस्कृतौ प्रादेशिको साहित्येषु प्रादेशिको भाषासु नीतिशास्त्रेषु नैकविधो शिल्पेषु विज्ञानेषु विज्ञानस्य शाखासु संस्कृतस्य अवदानानि सर्वतोभावेन बहुलप्रकारेण भूभो प्रदर्शितानि सन्ति। तथापि प्रश्नः जायते, किमस्ति संस्कृते, यत् संस्कृतम् अद्यापि पठनीयं पाठनीयं च। अद्यापि प्रश्नः जायते, संस्कृतं वस्तुतस्तु एका मृता भाषा इति। मृता भाषा, जननं करोति तज्झोपि मृता। एवमेव प्रतिभाति यत् ये एव भारतवासिनः जनाः संस्कृतं किञ्चिदपि न जानन्ति, ते एव संस्कृतपण्डितैः अपेक्षया संस्कृतं विशेषतया अधिकतररूपेण जानन्ति एव। एवमेव प्रतिभाति ये एव जनाः संस्कृतं न जानन्ति, ते एव जनाः संस्कृतम् अधिकतया जानन्ति इति। अतएव ईदृशी दशायां किं करणीयमिति, ईदृशी दशायां किं करणीयं, करणीयमस्ति एव, परन्तु प्रतिशोधपरायणतात् किमपि कार्यं न सिद्ध्यति।
अनादरस्य प्रत्युत्तरेनो अनादरत्तमेव देयम्। अनादरस्य प्रत्युत्तरेनो उपेक्षा रूपक प्रतिरोध देय। अनादरस्य प्रत्युत्तरेनो अधिकतर चर्चा एव कर्तव्या। अर्थात एतद् वक्तुं शक्यते यत् ईदृशी संस्कृतस्य दशायां अनादरस्य प्रत्युत्तरेण उपेक्षारूपक प्रतिरोध अधिकतरो चर्चा अधिकतरो पाठ इत्येते अस्माकं संस्कृतारुणागिनां संस्कृतरसिकानां च द्वे अस्ते अस्त्रे वर्तिते। अतएव करणीयम् अस्ति इति। एतद् न अस्माकं किञ्चिदपि करणीयं नास्ति, परन्तु अनादरस्य उत्तरं देयम् अनादरेण। अनादरस्य प्रत्युत्तरेण प्रतिरोध अधिकतरचर्चा इत्येते अस्माकं संस्कृतरसिकानां दे एव अस्त्रे चिरस्थायीरूपेण वर्तेते। अतएव अद्यतने विश्व संस्कृत दिवसावसरे सर्वान् प्रति आह्वान यत् संस्कृतस्य रक्षणं क्रियतां, संस्कृतं विना भारतवर्षस्य अस्तित्वं विपन्नमिति। संस्कृतं विना भारतं किम्? अधुना कस्मिन् भिन्नतर प्रसंगे आगमिष्यामि। संस्कृतभाषायां किं माधुर्यमस्ति? विल्सन महाभागेन उक्तम्, अमृतं मधुरं सम्यक् संस्कृतं हि ततोधिकम्। परं संस्कृते अमृतं अस्ति वा? यदि अस्ति तत् किम् अमृतम्? संस्कृतभाषायां किं माधुर्यमस्ति? किं वास्ति अभिनवत्वं? कानि कानि एव नैकविधानि वैशिष्ट्यानि तत्र संस्कृते विद्यन्ते, जानि अपरासु भाषासु न सन्ति एव? अर्थात् संस्कृते विशेषतः किमस्ति यत् भिन्नतरासु भाषासु भाषान्तरेषु न दृश्यन्ते? एतत्तु इदानीं सारतया आलोचनीयं, परं समयाभावेन सर्वं वक्तुं न शक्नोमि। किं न संस्कृतं वै इन्द्रजालमेकम् इति शिरोनाम्ना। वस्तुतु अत्र वक्तव्यं संस्कृते किमस्ति, संस्कृतस्य संस्कृतभाषायाः किं विशेषत्वमस्ति यद् विशेषत्वम् आङ्ग्लभाषायां फरसीभाषायाम् इत्यादि यूरोपीयभाषायां वा नास्ति एव। एतत्तु इदानीं समासेन आलोचनीयं। किं न संस्कृतं वै इन्द्रजालमेकम्? अर्थात् संस्कृतसाहित्ये यादृशी शब्दक्रीडा दृश्यते, संस्कृतभाषायां यादृशी शब्दक्रिया वर्तते, संस्कृत कविभिः यादृशी शब्दक्रीडा प्रयुक्ता, तादृशी अन्यत्र किं दृश्यते? न दृश्यते इति। सा शब्दक्रीडा भाषेन्द्रजालस्वरूपा इति मन्ये। भाषेन्द्रजालस्वरूपा अर्थात् संस्कृतम् एकम् इन्द्रजालं, संस्कृतमेकम् इन्द्रजालं स्वयमेव। तत्र या शब्दक्रीडा क्रियते तद्रूपं शब्दक्रीडा अपरासु भाषासु न दृश्यते इति वक्तव्यम्। अत्र चत्वारि उदाहरणानि प्रदीयन्ते, यत्र एतत् प्रतिपादितव्यं यत् संस्कृते शब्दक्रीडा यथा सम्भवति तथा अपरभाषासु कदापि न अवलोक्यते।
शब्द क्रीड़ा जगलरी ऑफ वर्ड्स संस्कृते तु एतत् परं दरीदृश्यते संस्कृतं व्यतिरिच्य एतत् अन्यत्र नोपलभ्यते समालोचकैः उक्तं किमस्ति संस्कृते किमस्ति विशिष्टं संस्कृते किमस्ति संस्कृत साहित्ये संस्कृत भाषायामिति तदुत्तरमत्र दीयते यत् शब्दक्रीडा अत्र वर्तते तत् भाषांतरेषु न दृश्यते अतएव संस्कृतमेकमिन्द्रजालं स्वयमिन्द्रजालं इति मन्ये चत्तारि उदाहरणानि प्रदीयन्ते अत्र एकैकशः चत्तारि उदाहरणानि दीयन्ते तन्मध्ये प्रथमम् उदाहरणं यथा एकमात्रम् एव व्यञ्जनवर्णमाश्रित्य एकमात्रम् ओन्ली वन एकमात्रमेव व्यञ्जनवर्णमाश्रित्य पूर्णाङ्गश्लोकस्य विरोचनं यथा संस्कृतभाषया सम्भवति तत् किं भाषान्तरेषु सम्भवति एकमात्रम् एव व्यञ्जनवर्णमाश्रित्य पूर्णाङ्गश्लोकस्य विरोचनं संस्कृते एव सम्भवति यथा महाकविना भारविना कृतं नकारम् इति अधिकृत्य विभक्तिजोकेन नकारशब्दस्य नकारयुक्तशब्दस्य अथवा पदानां प्रयोगः तेन कृतम् एकस्मिन् श्लोके यथा भारविना कृतं नकारमधिकृत्य परवर्तिनि काले माघेनापि एतत् कृतं दकारमादाय एकमात्रमेव व्यञ्जनवर्णमादाय पूर्णाङ्गश्लोकः कविप्रतिभायां सत्यामपि कविनां ईदृक्कर्म अपरभाषासु न परिलक्ष्यते एतस्य कारणं हि संस्कृतमेव संस्कृतभाषायां यत् सम्भवति तत् अपरासु भाषासु न दृश्यते उदाहरणं दीयते नकारमादाय एकः पूर्णाङ्गश्लोकः यद्यपि श्लोकपाठे एतत् प्रतिभाति यत् शब्दकाठिन्यं पदकाठिन्यं वर्तते तत्तु स्वाभाविकमेव श्लोकमिमं पठामि न ननु नुन्न नुन्नो नो नना ननु ना ननु दृश्यताम् एकः वर्णः अत्र प्रयुक्तः नकारः इति नुन्न नुन्नो ननुन्नेनो ननेना नुन्न नुन्ननुत् एतत्तु अर्थयुक्तं श्लोकोऽयम् अर्थयुक्तः छन्दसाबद्धः अलङ्कारयुक्तः अपि पुनरेकवारं पठामि न ननु नुन्न नुन्नो नो नना ननु ना ननु नुन्न नुन्नो ननुन्नेनो ननेना नुन्न नुन्ननुत् एषा एका शब्दक्रीडा शब्देन क्रीडितम् अत्र महाकविना भारविना श्लोकोऽयं किरातार्जुनीये दृश्यते पञ्चदशसर्गे चतुर्दशश्लोकः एकमात्रमेव व्यञ्जनवर्णमादाय एकः पूर्णाङ्गश्लोकः भारविना विरोचितः परवर्तिनि काले माघेनापि अपरः एकः श्लोकः रचितः स तु श्लोकः दकारम् अधिकृत्य दकारमाश्रित्य तच्छ्लोकं पठामि एकवारं दकारमादाय दाददो दुद्द दुद्दादि ददादो दुद्दि ददः दुद्दादं दददे दुद्दे ददादो ददो दो ददः पुनरेकवारं दाददो दुद्द दुद्दादि ददादो दुद्दि दद्दः दुद्दादं दददे दुद्दे ददादो ददो दो ददः एषः श्लोकः अपि
अर्थेन युक्त छंदसाबद्ध गुण रसादि अलंकार युक्त श्लोकयम दृश्यते शिशुपाल वधे महाकाव्ये ऊनविंशतम सर्गे चतुर्दशाधिक शततम श्लोक शिशुपाल वधे। अतः किं दृश्यते एकमात्रम् एक व्यंजन वर्णमादाय एक श्लोक विरचित एतत् किं न भाषेन्द्र जाल स्वरूपम् एतत् किं न इंद्रजालम् ततः किमत इंद्रजालम्। अथ द्वितीयम् उदाहरणं दीयते द्वितीयम् उदाहरणं यथा एकस्मिन् श्लोके व्यंजन वर्णानां क्रमः एकस्मिन्नेव श्लोके व्यंजन वर्णानां क्रमः व्यंजन वर्णानां आनुपूर्वेण प्रयोगः अर्थात् संस्कृत वर्णमालाया क्रमम् अनुसृत्य क ख ग घ ङ च छ ज झ ञ इत्यादि क्रमम् अनुसृत्य श्लोकस्य विरोचनम् एतदपि सम्भवति। आम् एतदपि सम्भवति केवलं संस्कृतभाषायाम् अपरासु भाषासु एतत् न कल्प्यते। एकस्मिन्नेव श्लोके व्यञ्जनवर्णानां क्रमम् अधिकृत्य श्लोकः रचितः तद्यथा श्लोकयं पठ्यते मया यत्र व्यञ्जनवर्णानां क्रमः दीयते व्यञ्जनवर्णानां क्रमः अवश्यमेव विभक्तियोगेन क खगौ घं चिच्छौ जा झाङौ टौठि डड्ढनः तथो दधिन पफर बारभीर मयः रिल्वाशीशां सह। पुनरेकवारं पठामि क खगौ घं चिच्छौ जा झाङौ टौठि डड्ढनः अत्र मूर्धन्य न इति तथो दधिन पफ बारभीर्मय रिल्वाशीशां सह। श्लोकयं दृश्यते भोजस्य सरस्वती कंठाभरणे द्वितीय खंडे त्रिषष्ट्यधिकद्विशततम श्लोक एतत् श्लोक परिलक्षते भोजस्य सरस्वती कंठाभरणे द्वितीय खंडे अत्र व्यञ्जनवर्णानां क्रमम् अधिकृत्य सम्पूर्णः श्लोकः रचितः तत्तु विभक्तियोगेन अलङ्कारयोगेन अर्थयोगेन छन्दसायुक्तः अपि। पुनरपि किमेतत् न भाषेन्द्रजालस्वरूपम् एव एतत् किं भाषेन्द्रजालं न ईदृशी शब्दक्रिया कुत्र प्राप्यते एषा शब्दक्रिया संस्कृतं व्यतिरच्य अन्यत्र प्राप्यते किं न कदापि। इदानीं तृतीया शब्दक्रिया वर्ण्यते इदानीं तृतीया शब्दक्रिया इन्द्रजालस्वरूपिणी इन्द्रजालस्वरूपिणी इज संस्कृत नॉट मैजिक और मैजिकल एक्ट बाय इटसेल्फ उभयमुखी पद्यम जत संस्कृत भाषया श्लेष पद्यम इति अभिधीयते उभयमुखी पद्यम उभयमुखी लेफ्ट टू राइट एंड राइट टू लेफ्ट उभयमुखी पद्यम श्लेष काव्यम बा जत्तु आंगल भाषया पैलिंड्रोम अथवा बाइडायरेक्शनल पोएट्री इति कथ्यते उभयमुखी पद्यम उभयमुखी जत्र पद्यानां वामागतिश्च अस्ति अपितु दक्षिणागतिश्च अस्ति उभयमुखी उभयमुखिनत्वम् इति अत्र विशिष्टं विशिष्टत्वम् उभयमुखी पद्यं यत्तु अत्र संस्कृतभाषया बुधै श्लेषपद्यम् इति कथ्यते तद् संस्कृतभाषायां दृश्यते
एतादृशी पद्ये वर्णाः वस्तुतस्तु प्राथम्येन वामतः दक्षिणपर्यन्तं तथा दक्षिणतः वामपर्यन्तं पठनीयाः भवन्ति। अवश्यमेव अर्थयुक्तं अवश्यमेव पद्यं अर्थयुक्तं भवति, परन्तु वामतः दक्षिणपर्यन्तं प्राथम्येन पठनीयं, तत्परं दक्षिणात् वामपर्यन्तं पठनीयम्। कस्मिंश्चित् पद्ये एकस्मिन् एव समस्त पदे, एकस्मिन् एव समस्त पदे, समस्त पदं समासयुक्तम् इत्यर्थः। कस्मिंश्चित् पद्ये एकस्मिन् एव समस्त पदे कस्मिंश्चित् पद्ये वा सामग्रिकरूपेण संपूर्णश्लोकस्य प्रथमपादात् आरभ्य अन्तिमपादपर्यन्तं तथा अन्तिमपादात् अपि आरभ्य प्रथमपादपर्यन्तं वर्णाः पठनीयाः भवन्ति। एतदपि छन्दसाबद्धम् अर्थेन युक्तं गुणालङ्काररसादीना समन्वितम्। उदाहरणं दीयते भारवेः किरातार्जुनीये पञ्चदश सर्गे पञ्चविंशति श्लोकः, श्लोकयम् आङ्ग्लभाषया पेलियन्ड्रम् इति कथ्यते। देवाकामिनी कवादे बाहिकस्वस्व काहिबा काकारेभो बरे काका निःसभव्यो व्यवसनि। पुनरेकवारं पठामि। देवाकानि निकाबादे दृशतां देवाकानि देवाकानि इति श्लोकस्य प्रथमार्धस्य प्रथमपादस्य प्रथमार्ध, अत्र देवाकानि इति दृश्यते। प्रथमपादस्य द्वितीयो भागः निकाबादे, देवाकानि विपरीतक्रमेण पठ्यते निकाबादे। प्रथमपादस्य द्वितीयार्धे बाहिकस्व स्वकाहिबा, बाहिकस्व इति प्रथमपादस्य द्वितीयार्धस्य प्रथमांशः, तत्तु द्वितीयार्धस्य द्वितीयांश स्वकाहिबा, अर्थात् बाहिकस्व इति विपरीतक्रमेण पठ्यते द्वितीयांशे स्वकाहिबा। एवमेव द्वितीयपादे काकारेभो भरे काका, काकारेभो इति द्वितीयपादस्य प्रथमार्धस्य प्रथमांशः, काकारेभो द्वितीयपादस्य प्रथमार्धस्य द्वितीयांशः, तत्र किं पठ्यते भरे काका, काकारेभो इति विपरीतक्रमेण पठ्यते भरे काका। द्वितीयपादस्य द्वितीयार्धस्य प्रथमांशः निःसभव्य, निःसभव्य तत्तु विपरीतक्रमेण उच्यते व्यहस्वनि। निःसभव्य इति द्वितीयपादस्य द्वितीयार्धस्य प्रथमांशः, द्वितीयपादस्य द्वितीयार्धस्य द्वितीयांशः विपरीतक्रमेण पठ्यते व्यवस्यनि इति। एतत्तु दृश्यते किरातार्जुनीये पञ्चदश सर्गे पञ्चविंशतिसमश्लोकः। एतत्तु काव्यम्, एतत्तु पद्यं कदापि विलोमकाव्यमिति उच्यते। संस्कृतभाषा एतादृशकाव्यं कदापि अनुलोमप्रतिलोमकाव्यं कदापि विलोमकाव्यम् इति अभिधीयते। अनुलोमप्रतिलोमकाव्यं विलोमकाव्यं यत्तु आङ्ग्लभाषया पेलिन्ड्रम् अथवा बैडैरेक्शनल् पोएट्रि इति इत्यनेन अभिधीयते। विलोमकाव्यं विलोमकाव्यस्य उदाहरणमपि दातव्यम्।
ईदृशी काव्यानि अपि अर्थेन युक्तानि एतत्तु शब्दबम् ईदृशानि काव्यानि केवलं नु बगळंबळ इति दृश्यते अर्थेन युक्तानि छन्दसाबद्धानि गुणालंकार रसादिना समन्वितानि एतत् किं न स्वयं इन्द्रजालम् एतत् किं न स्वयं इन्द्रजालम् इव प्रतिभाति अस्मान् तत्र अपरमेकम् उदाहरणं दीयते यत्र अनुलोम प्रतिलोम क्रमः परिलक्षते विलोम काव्यं दैवज्ञ सूर्य महाकविना विरचितं रामकृष्ण विलोम काव्यं संधान काव्यमिति चतुर्थ वैशिष्ट्यं वैशिष्ट्यमपि अस्ति संधान संधान काव्यं किं संधान काव्यमिति यत्र एकस्मिन् एव श्लोके बहुविधानि उपाख्यानि समान्तरलयतया वर्ण्यन्ते समान्तरलय श्लोकः केवलं एक एव परन्तु आख्यानानि बहुविधानि उपाख्यानानि नैकविधानि तत्तु संधान काव्यमिति उच्यते यत्र प्रत्येकस्य श्लोकस्य अर्थद्वयम् अर्थत्रयम् अर्थचतुष्टयम् अर्थपञ्चकम् अर्थषष्टकम् अपि तु कदाचित् अर्थसप्तकम् एव अस्ति अर्थसप्तकमेव अस्ति अर्थात् एकस्मिन् श्लोके सप्त उपाख्यानानां वर्णनं प्रदीयते कविना एकम् उदाहरणम् अत्र दातव्यं जैनाचार्येण महाकविना मेघविजयेन रचितं सप्तसन्धानकाव्यम् तत्र किमस्ति सर्वे एव श्लोकाः सप्त उपाख्यानानि वर्णयन्ति तस्यां नित्यरतेः सुतेव सुभगा यज्ञे समस्साद्भूता सेयं शारदचन्द्रिकेव कृतीनां कुर्यात् दृश्यम् उत्सवम् पुनरेकवारं पठामि तस्यां नित्यरतेः सुतेव सुभगा यज्ञे समस्साद्भूता सेयं शारदचन्द्रिकेव कृतीनां कुर्यात् दृश्यम् उत्सवम् अत्र किं वर्ण्यते वस्तुतस्तु एतद् वक्तुं शक्यते यदत्र सप्त उपाख्यानानि वर्ण्यते सप्त उपाख्यानानि अत्र सामान्तरालिकतया सप्त उपाख्यानानि बिभ्रन्त्रे महाकविना जैनाचार्येण मेघविजयेन अत्र रामचन्द्रं तत्परं श्रीकृष्णं तत्परं जैनाचार्यं ऋषभदेवं जैनाचार्यं शान्तिनाथं तत्परं जैनाचार्यं नेमिनाथं एतत्परं जैनाचार्यं पार्श्वनाथं तत्परं जैनाचार्यं महावीरम् उद्दिश्य सप्त उपाख्यानानि समान्तरालदृष्ट्या वर्णितानि एकः एव श्लोकः तस्मिन् श्लोके सप्त उपाख्यानानि सामान्तरालिकतया वर्ण्यन्ते जैनाचार्येण मेघविजयेन एतत् किं द इन्द्रजालं लिङ्ग्विस्टिक् मेजिक् मेजिक् बै इट्सेल्फ् देट् इस् संस्कृत् किमेतद् न भाषेन्द्रजालं लिङ्ग्विस्टिक् मेजिक्
अपरमेकम् उदाहरणं मया दीयते रामकृष्ण विलोम काव्यात् जत्तु महाकविना दैवज्ञ सूर्येण विरचितं तत्तु पठामि तत् श्लोकः अत पठ्यते ततानो दामो प्रमोदापदाय नेमे रुचामस्वनो सुन्दराक्षी क्षीरादसुं न स्वमचारु मेने जदापो दामो प्रमोदानतातः अत किं दृश्यते प्रथमपादस्य विपरीतक्रमः द्वितीयपादे दृश्यते विपरीत क्रमेण पठ्यते तत्तु अर्थयुक्तम् ततानो दामो प्रमोदा पदाय इति प्रथम पादस्य प्रथमार्धस्य प्रथमांश दृश्यतां द्वितीय पादस्य द्वितीयार्धस्य द्वितीयांश तत्र किमुच्यते तत्र किं लिख्यते जदापो दामो प्रमोदा नतातो विपरीत क्रमेण पठ्यताम् दृश्यते ततानो दामो प्रमोदापदाय इति विपरीत क्रमेण दीयते तत्परं नेमे रुचामस्वन सुन्दराक्षी एतत्तु प्रथमपादस्य द्वितीयार्थः दृश्यतां द्वितीयपादस्य प्रथमांशे किं लिख्यते महाकविना क्षीरादसुं न स्वचारु मेने नेमे रुचामस्वन सुन्दराक्षी इति प्रथमपादस्य द्वितीयार्धस्य तृतीयार्ध एष एव अंशः द्वितीयपादस्य प्रथमार्धे विपरीतक्रमेण उच्यते नेमे रुचामस्वन सुन्दराक्षी इति विपरीत क्रमेण किं पठ्यते क्षीरादसुं न समचारु मेने एतत् किं इन्द्रजालं भाषया इन्द्रजालप्रदर्शनम् एतत् किं न एतत् केवलं संस्कृतभाषायामेव सम्भवति अपरासु भाषासु एतत् कदापि न कल्प्यते किम् एतत् न भाषेन्द्रजालम् अतएव वक्तुं शक्नोमि संस्कृतभाषायां किमस्ति संस्कृतभाषया किमस्ति विशिष्टम् इति विशिष्टजनैः वारं जिज्ञास्यते किमस्ति विशिष्टं संस्कृते दृश्यतां किमस्ति संस्कृते शब्दक्रीडा अस्ति जा शब्दक्रीडा विश्वसाहित्ये कुत्रापि एव न दृश्यते विश्वसाहित्ये संस्कृतं व्यतिरच्य एषा शब्दक्रीडा कासु भाषासु न परिलक्ष्यते न दृश्यते न तु कल्प्यते एव किं न संस्कृतं वै इन्द्रजालमेकम् एतत् सूत्रं किम् अवश्यमेव संस्कृतमेव स्वयमिन्द्रजालम् अत एव संस्कृतस्य रक्षणं कुर्यात् संस्कृतस्य रक्षणं विना भारतवर्षस्य रक्षणं न सम्भवति भारतवर्षस्य रक्षणं विना अस्माकं रक्षणम् एव न सम्भवति अस्माकं रक्षणं विना विश्वस्य रक्षणम् अपि न सम्भवति अत एव संस्कृताय जीवनं संस्कृताय एव जीवनदानम् एवमस्तु समयाभावेन सर्वं वक्तुं न शक्नोमि धन्यवादाः सर्वान् संस्कृतरसिकान् नमस्कृत्य अत्रैव विरमामि नमस्काराः